प्रथम चरित्रस्य ब्रह्मा ऋषि महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदः स्वरूपं स्त्री महाकाली प्रीत्यर्थे प्रथम चरित्रपाठे विनियोगः ध्यानम् ओम खड्गं चक्रगदेषु चापपरिघान् शूलं भुसोण्डीं शिरः शङ्खं सन्दधतीं करस्त्रिनयनां सर्वाङ्गभूषाव्रतां नीलास्माद्युतिमास्य पाददशकां सेवे महाकालिकां यामास्तौ स्वभिते हरौ कमलजो हन्तुं मधुं कैटभम्। ओम नमः चण्डिकायै। ओम या देवी सर्वभूतेषु छाया रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ओम अयं मार्कण्डेय उवाच या देवी सर्वभूतेषु छाया रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सावर्णेश्वर्यतनयो यो मनो गद्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद्गततो मम। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। महामायानुभावेन यथा मन्वन्तराधिपा सा बभूव महाभागा सावर्णिस्तनयोरवे। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। स्वारोचिषेन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजा भूत् समस्ते क्षितिमण्डले। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। तस्य पालयता सम्यक् प्रजापुत्रौ निवौरसान् शत्रवो भूपा कोला विध्वंसिनस्तदा। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। न्यूनैरपिशतैर्युद्धे गोला विध्वंसिविर्जिता। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। तथा सुपुरमायातो निजदेशाधिपो भवत् आक्रान्ता सा महाभागैस्तदा प्रबलार्भिः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। उपद्रैर्बलभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चावृतं च पुत्रापि सुपुरे ततः। सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ततो नमस्तस्यै नमो नमः। ततो मृगया व्याजेन रता सौम्या स भूपतिः एकाकी है मारुह्य जगाम गहनं वनम्। सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सतत्राश्रुदासीदा द्विजवर्वस्य मेधसा प्रशान्तस्वापदाकीर्णं मुनिशिष्योपशोभितं। या देवी सर्वभूतेषु नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। तस्मिन् मुनिवराश्रमे या देवी सर्वभूतेषु छाया
छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै सोचिन्तयत्तदा तत्र ममत्वाकृश्चेतना मत्पूर्वैपालितं पूर्वं मया हीनं पुरं हितत्। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या न जाने सा प्रधानो मे शूरहस्ति सदा मदा। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। मम वैरिव संज्ञाता कान् भोगानुपलप्सते ये ममानुगता नित्यं प्रसादधन भोजनैः। सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमो नमः। अनुवृत्तिं ध्रुवं तेत्या कुर्वन्त्यन्तिमहीवृताम् असग्मयशीलस्ते कुर्वन्ति सततं व्ययम्। या देवी सर्वभूतेषु छायारूपेण संस्थिता या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सन्त दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यत् सततं चिन्तयामास पार्थिवा। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। तत्र विप्रासमाभ्यासे वैषमेकं ददर्श सा सतष्टेन कस्तुम्भो हेतुश्चागमनेत्रका। सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सशोकैव कस्मातं दुर्मना इव लक्ष्यसे इत्याकर्मशस्तस्या भूपतेः प्रणयोदितं। या देवी सर्वभूतेषु छायारूपेण संस्थिता या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इत्याकर्मस्यावनतो नृपं। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु नमस्तस्यै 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 नमो नमः। वैश्य उवाच या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। मुत्तन्नोतनाम्बुले या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु पुत्रधारे निरस्तस्य धनलोभात् साधुभ्यो विहीनस्य धनैर्धारे पुत्रराधाय मे धनम्। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वनमभ्यागतो दुःखी निरतस्याप्तबन्धुः सोऽहं न वेदि पुत्राणां कुशलाकुशलात्मिकां। या देवी या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। प्रभृतिं सुजनानां च दाराणां च संस्थिता किं नु तेषां गृहे क्षेमं मक्षेमं किं नु साम्प्रतम्। सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। कथं ते किं नु सद्वृत्ता दुर्वृत्ता किं नु मे सुता। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या इन्द्रस्तो
भवान् लुब्धै पुत्रधारादिवृधनै या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै वैश्य उवाच या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै एवमेतद्यथा प्राह भवानन्वद्गतं वचा या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः किं करोमि न बध्नाति मम निष्ठुरतां मना यै सन्ततिस्नेहं धनलुब्धै निराकृता या देवी सर्वभूतेषु छायारूपेण संस्थिता या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः पतिस्वजनहार्दं च हार्दित्वेष मे मनः किमेतन्नाभिजानामि जानन्नपि महामते या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः यत्प्रेम प्रवणं चित्तं विगणेष्वपि बन्धुषु तेषां कृते विनिश्वासो दौर्मनस्य न जायते या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः करोमि किं यन्मनस्तेषु प्रीतेषु निष्ठुरं या देवी सर्वभूतेषु छायारूपेण संस्थिता या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः निसंपस्थितौ या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः गत्वा दूतौ यथा न्यायमतारं तेन संविदं या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै उपविष्टौ कथाकाश्चक्रतुर्वैश्य पार्थिवौ या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै राजोवाच या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु नमस्तस्यै नमो नमः भगवस्त्वमहं द्रष्टुमिच्छाम्येकं वदतु तत् या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु नमस्तस्यै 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 नमो नमः छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः जानो या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः जानतोऽपि यथा गच्छा किमेतन्मुनिसत्तमा अयं च निकृता पुत्रै दारे वृत्ते ततोचिता या देवी सर्वभूतेषु या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः दुःखितौ या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमो नमः दृष्टदोषेऽपि विषये ममत्वा कृष्णमानसा तत्किमेतन्महाभागा यन्मोहो ज्ञानिनोरपि या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः ममास्या च भवात्येषा विवेकानन्दस्य मोहिता या देवी सर्वभूतेषु छाया
छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः ऋषिर्वाच या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः जन्तुर्विषय गोचरे या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः एवं पृथक् पृथक् दिवान्धा प्राणिना केचिद्रात्रावन्धा सदा परे या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु नमस्तस्यै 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 नमो नमः केचिद्दिवा तथा रात्रौ प्राणिनस्त्रिदृष्ट्या ज्ञानिजो मनुजा सत्यं किं नु तेन हि केवलं या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः अनिना सर्वे पशुपक्षी मृगादया ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु नमस्तस्यै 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 नमो नमः या ज्ञानेऽपि सतिपश्यैतान् वतङ्गाञ्च वदन्तु या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै मोक्षादृतान् मोहान् पीड्यमानान् अपेक्षुता मानुषा मनुजा व्याघ्रा सा विलासा सुतान् प्रति या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु नमस्तस्यै नमो नमः लोभात् मृत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममता वर्ते मोहगर्ते निवादिता या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः महामाया प्रभावेण संसारे स्थितकारिणा तन्नात् विस्मयाकार्यो योगनिद्रा जगत्पते या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः महामाया हरिश्चैषा तया सम्मोह्यते जगज्ञानिनामपि चेतांसि देवी भगवती सा या देवी सर्वभूतेषु नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः बालादक्षमाया महामाया प्रयच्छति तया विश्वते विश्वं जगते चराचरं सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः सैषा प्रसन्ना वरदान्ना भौतिमुक्तये सा विद्या परमा मुक्तिर्हेतुभूता सनातनी या देवी सर्वभूतेषु छायारूपेण संस्थिता या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः सर्वेश्वरीश्वरी या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै राजोवाच या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै भगवन् कायसा देवी महामायेतियां भवान् या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै सा कर्मास्यास् किं तुजा यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमस्तस्यै
नमस्तस्यै नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थम् आविर्भविष्यायदा या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता या देवी या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै दृष्ट्वा तां सुरौ चोग्रौ प्रसुप्तं च जनार्दनं दृष्ट्वा देवीं तामेकाग्रते स्थिता या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु नमस्तस्यै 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 नमो नमः विवर्धनार्थ हरेर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं संहारकारिणीं या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः ब्रह्मोवाच या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः तुम सुधातुमहि वषट्कारासुरात्मिका या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी यानुचार्या विशेषता या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो त्वमेव संध्या सावित्री त्वं देवी जन्नी परा त्वयि तद्धारते विश्वं त्वयि तत्सृजते जगत् या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः त्वयि तत्पाल्यते देवी त्वत्सन्ते च सर्वदा विशिष्टो सृष्टिरूपत्वं विश्वरूपा च पालने या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै या देवी सर्वभूतेषु रूपेण संस्थिता नमस्तस्यै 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 नमो नमः तथा संहृतिरूपान्ते जगतोऽसि जगन्मयी महाविद्या महामाया महामेधा महास्मृति या देवी सर्वभूतेषु या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः च भवती महादेवी महाश्वरी प्रकृतिस्त्वं च सर्वत्र गुणत्रय विभावनी या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः कालरात्रिर्महारात्रिर्महोरात्रि सदारुढा त्वं स्त्रीस्त्वमेश्वरी त्वं विष्णुं बुद्धिर्बोधलक्षणा या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः
नमः खड्गी शूलिनी घोरा गदनी चक्रणी तथा या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः परापराणां परमां त्वमेव परमेश्वरी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै यत्किंचित् गुरुजसु सततत्किलात्मिके या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता या देवी सर्वभूत नमस्तस्यै नमो नमः सो देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः शोभनिद्रावसन्नीता कस्त्वामि स्तुतिमहेश्वरा विश्वो शरीरगणामयमीशान एव च या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः कारिदास्ते यतोतस्त्वं कायस्तोतुं शक्तिमान् भवेत् सा तुमित्थं प्रभावै स्वरितारै देवी संस्थिता या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः मोह्यैतो दुराधर्षा वसुरो मधुकैटभौ प्रबोधं च जगत् स्वामी नियतामच्युतो लघु या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः बोधे या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः ऋषिर्वाच या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः एवं स्तुता तथा देवी तामसी तत्र वेदसा या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः नियन्तो मधुकैटभौ नेत्रस्य नासिका बाहु हृदयवेष्टतो रसा या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै दीर्घं दर्शने तस्थो ब्रह्मणो व्यक्तिजन्मना उदस्थो च जगन्नाथस्तया मुक्तो जनार्दना या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः वेश्यना तथा सा तदृशे जतौ मधुकैटभौ दुरात्मानावद्वीर पराक्रमौ या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः क्रोधरक्ते चढ़ावन्तु ब्रह्माण्डोद्यमौ समुत्थाय तदस्ताभ्यं युधे भगवान् या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु नमस्तस्यै नमो नमः व्याधिबलोन्मत्तो महामाया विमोहितौ या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः भगवान् उवाच या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै भवेतावद्य मे तुष्टो मम बध्यावभावि या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै किमन्येन वरेणात्रा एतावद्धिं व्रतं मम या देवी सर्व
सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः विष्णुवाच या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमो नमः वंचिताभ्यां सर्वमापमयं जगत् या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विलोक्यताभ्यां गतो भगवान् कमलेक्षणा अहं दैनवत्रोर्विशयनेन परिवृता या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमस्तस्यै या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः तथे युक्ता भगवता शङ्खचक्रगदा व्रता कृत्वा चक्रेण वैच्छिन्ने या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः ब्रह्मणा संस्कृता संप्रभावमस्या देव्यास्तु भूया सर्वदामिते ऐं ॐ या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः जय